अथाष्टसप्ततितमोऽध्यायः श्रीशुक उवाच शिशुपालस्य शाल्वस्य पौण्ड्रकस्यापि दुर्मदिः परलोकगतानां च कुर्वन् पारोक्ष्यसौहृदम् एकः पदातिः संक्रुद्धो गदापाणिः प्रकम्पयन् पद्भ्यामिमां महाराज महासत्त्वोऽभ्यदृश्यत तं तथा यान्तमालोक्य गदामादाय सत्वरः अवप्लुत्य रथात् कृष्णः सिन्धुं बेलेव प्रत्यधात् गदामुद्यम्य कारुषो मुकुन्दं प्राह दुर्मदः दिष्ट्या दिष्ट्या भवानद्य मम दृष्टिपथं गतः त्वं मातुलेयो नः कृष्ण मित्रध्वं मां जिघांससि अतस्त्वां गदया मन्द हनिष्ये वज्रकल्पया तर्ह्यानिर्ण्य मुपैम्यज्ञ मित्राणां मित्रवत्सलः बन्धुरूपमरिं हत्वा व्याधिं देहचरं यथा एवं रूक्षैस्तुदन् वाक्यैः कृष्णं तोत्रैरिव द्विपं गदया ताडयन्मूर्ध्नि सिंहवद् व्यनदच्च सः गदयाभिहतोऽप्याजौ न च चालो यदूद्वहः कृष्णोऽपि तमहन् गुर्व्या कौमोदक्यास्तनान्तरे गदा निर्भिन्नहृदया उद्भमन् रुधिरं मुखात् प्रसार्य केशबाहुभङ्ग्रीन् धरण्यां न्यपतद्व्यसुः ततः सूक्ष्मतरं ज्योतिः कृष्णमाविशदद्भुतम् पश्यतां सर्वभूतानां यथा चैद्यवधे नृप विदूरथस्तु तद्भ्राता भ्रातृशोकपरिप्लुतः आगच्छदसि चर्मभ्याम् उच्छ्वसंस्तज्जिघांसया तस्य चापततः कृष्णश्चक्रेणाक्षुरनेमिना शिरोजहार राजेन्द्र सकिरीटं सकुण्डलम् एवं सौभं च शाल्वं च दन्तवक्त्रं सहानुजं हत्वा दुर्बिषहानन्यैरीडितः सुरमानवैः मुनिभिः सिद्धगन्धर्वैर्विद्याधरमहोरगैः अप्सरोभिः पितृगणैर् यक्षैः किन्नरचारणैः उपगीयमानविजयः कुसुमैरभिवर्षितः मृतश्च वृष्णिप्रवरैर्विवेशालङ्कृताम् पुरीम् एवं योगेश्वरः कृष्णो भगवान् जगदीश्वरः ईयते पशुदृष्टीनाम् निर्जितो जयतीति सः श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवैः तीर्थाभिषेकव्याजेन मध्यस्थः प्रययौ किल स्नात्वा प्रभासे सन्तर्प्य देवर्षी पितृमानवान् सरस्वतीं प्रतिश्रोतम् ययौ ब्राह्मणसंवृतः पृथूदकं बिन्दुसर स्त्रितकूपं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनामनुयान्येव गङ्गामनु च भारत जगामनैमिषं यत्र ऋषयः सत्रमासते तमागतमभिप्रेत्य
मुनयो दीर्घसत्रिणः अभिनन्द्य यथा न्यायं प्रणम्योत्थाय चार्चयन् सोर्चितः सपरिवारः कृतासनपरिग्रहः रोमहर्षणमासीनं महर्षेः शिष्यमैक्षत अप्रत्युत्थायिनं सूत मकृतप्रौहणाञ्जलिम् अध्यासीनं च तान् विप्रांश्चुकोपोद्वीक्ष्य माधवः कस्मादसाभिमान् विप्रानध्यास्ते प्रतिलोमजः धर्मपालांस्तथैवास्मान् बधमर्हति दुर्मतिः ऋषेर्भगवतो भूत्वा शिष्योऽधीत्य बहूनि च सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्याविनीतस्य वृथा पण्डितमानिनः न गुणाय भवन्ति स्म नटस्येवादितात्मनः एतदर्थो हि लोकेऽस्मिन्नवतारो मया कृतः बध्यामे धर्मध्वजिनस्ते हि पातकिनोऽधिकाः एतावदुक्त्वा भगवान् निवृत्तो सद्वधादपि भावित्वात्तं कुशाग्रेण करस्थेनाहनत् प्रभुः हा हेति वादिनः सर्वे मुनयः खिन्नमानसाः ऊचुः सङ्कर्षणं देव मधर्मस्ते कृतः प्रभो अस्य ब्रह्मासनं दत्तमस्माभिर्यदुनन्दन आयुश्चात्माक्लमं तावत् यावत् सत्रं समाप्यते अजानतैवाचरितस्त्वया ब्रह्मबधो यथा योगेश्वरस्य भवतो नाम्ना योऽपि नियामकः यद्येतद्ब्रह्महत्यायाः पावनं लोकपावन चरिष्यति भवाल्लोक सङ्ग्रहोऽनन्यचोदितः श्रीभगवानुवाच करिष्ये बधनिर्वेशं लोकानुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् स तु विधीयताम् दीर्घमायुर्वतैतस्य सत्त्वमिन्द्रियमेव च आशासितं यत्तद्ब्रूत साधये योगमायया ऋषय ऊचुः अस्तस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वचः सत्यं तथा राम विधीयताम् श्रीभगवानुवाच आत्मा वै पुत्र उत्पन्ना इति वेदानुशासनं तस्मादस्य भवेद्वक्ता आयुरिन्द्रियसत्त्ववान् किम्बह कामो मुनिश्रेष्ठा ब्रूताहं करवाण्यथ अजानतस्त्वपचितिं यथा मे चिन्त्यतां बुधाः ऋषय ऊचुः इल्वलस्य सुतो घोरो वल्वलो नाम दानवः स दूषयति नः सत्र मेत्यपर्वणि पर्वणि तं पापं जहिदाशारः तन्नः शुश्रूषणं परम् पूयशोणितबिण्मोत्र सुरामांसाभिवर्षिणम् ततश्च भारतं वर्षं परीत्य सुसमाहितः चरित्वा द्वादश मासांस्तीर्थस्नायि विशुध्यसे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवचरित्रे
वल्वलवधोपक्रमो नाम अष्टसप्ततितमोऽध्यायः।